वाग्निगर्वचिबिम्ब श्रीप्रदो वाणीप्रदायकः सर्वसिद्धिप्रद शर्वतनयः शर्वरीः प्रियः सर्वात्मक सृष्टिकर्ता देवानिताचितः शिवः सिद्धिबुद्धिप्रद शान्तो ब्रह्मचारी गजाननः द्वैमातुरो मुनिस्तुत्यो भक्तविघ्नविनाशन एकदन्तश्चतुर्बाहुश्चतुर शक्तिसंयुतः लम्बोदर शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः काव्योग्रहपतिकामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धार्चितपदाम्बुजः बीजापूर फलासक्तो वरदः शाश्वतकृती द्विजप्रियो वीतभयो गदी चक्रिक्षु चापकृ श्रीदार्जगुत्पलकरः श्रीपतिस्तुतिहर्षितः कुलाधिगेता जटिलश्चन्द्रचूडो मरेश्वरः नागयज्ञोपवीती च कलिकल्मषनाशन स्थूलकण्ठ स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डो गणिधीरो वागीश सिद्धिदायकः दूर्वा बिल्वप्रिय कान्त पापहारी समाहितः आश्रित श्रीकर सौम्यो भक्तवाञ्छितदायकः शान्तोच्युता च कैवल्यो सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदो व्यक्तमूर्तिरमूर्तिमान् शैलेन्द्रतनुजोत्सङ्गखेलनोत्सुकमानसः स्वलावण्यसुधासारजितमन्मथविग्रहः एकः समस्तजगदाधारो मायी मूषकवाहन रमार्चितो विधिश्चैव श्रीकण्ठो विबुधेश्वरः स्वलावण्यसुधासारजितमन्मथविग्रहः एकः समस्तजगदाधारो मायी मूषकवाहन रमार्चितो विधिश्चैव श्रीकण्ठो विबुधेश्वरः चिन्तामणि द्वीपपतिः परमात्मा गजाननः हृष्टस्तुष्ट प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुम् यः पूजयेदनेनैवैव भक्त्या सिद्धिविनायकम् दूर्वादलैः बिल्वपत्रैः पुष्पैर्वाचमनाक्षतैः सर्वान् कामानवाप्नोति सर्वविघ्नैः प्रमुच्यते इति भविष्योत्तरपुराणे विनायकाष्टोत्तरशतैः सर्वान् कामानवाप्नोति सर्वविघ्नैः प्रमुच्यते इति भविष्योत्तरपुराणे विनायकाष्टोत्तरशतम् स्तोत्रम्।